హరే కృష్ణ నారాయణీయము రెండవ దశకము మహత్యము ఒకటవ రావు సూర్యస్పర్ధి కిరీటూర్ధతి ప్రోద్భాసి పాళాంతరం కారుణ్యాకులనేత్రమాత్ర उल्लासं सुना सापुटं गण्डोऽद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभं त्वद्रूपं वनमाल्यहारपटल श्रीवत्सदि प्रंभजे कृष्णाकेयूराङ्गदकङ्कनोत्तममः नाङ्गुलीयाङ्कितः श्रीमद्बाहुचतुष्कसङ्गतगदा शङ्खारिपङ्केरुहा काञ्चित् काञ्चन काञ्चिलाञ्चितलसत् पीताम्बरालम्बिनी आलम्बेविन विमलाम्बुजच्युतिपदां मूर्तिं दवार्तिच्छिदम् कृष्ण यत्रैलोक्यमहीयसोऽपि महितं संमोहनं मोहन कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वत्रूपमाचर्यतोपि आश्चर्यं भुवनेन कस्य कुतुकं पुष्णाति विष्णो विभो कृष्णा तत्तादृग्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्ते ते नास्यापत कष्टमच्युत विभो त्वद्रूपमानोज्ञक प्रेमस्थैर्यमयात् चापलबलात् चापल्यवार्तोऽदभूत् कृष्णा लक्ष्मीस्तावकरा वेयं परेष्व अस्मिन्नन्यदपि प्रमाणमधुना वक्ष्या <coughs> वक्ष्यामि लक्ष्मीपते ये त्वध्या न गुणानुकीर्तनरस सक्ता हि भक्ता जनाः वसति स्थिरैव दयिता प्रस्तावदत्तादर कृष्णा एवं भूतमनोज्ञता नवसुधा निष्यन्दसन्दोहनं त्वद्रूपं परिचिद्रसायनमयं चेतोहरं हरं शृण्वतां सद्यः प्रेरयते मतिं मदयते रोमाञ्चयत्यङ्गकम् व्यासिञ्चत्यपि शीतभाष्पविसरैः आनन्दमूर्च्छोद्भवैः कृष्णा एवं भूततया हि भक्त्यभिहितो योगस्य योगद्वयात् कर्म ज्ञानमयाद्भृशोत्तमतरो योगीश्वरैर्गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेम प्रकर्षात्मिका भक्तिर्निश्रममेव रमावल्लभ कृष्ण निष्कामं नियतस्वधर्मचरणं यत्कर्मयोगाभिदं तद्धूरेत्यफलं यदौपनिषद् ज्ञानोपलभ्यं पुनः तत्त्वव्यक्ततया सुदुर्गमतरं चित्तस्य तस्माद्विभो त्वत्प्रेमात्मकभक्तिरेव सततं स्वादीयसी श्रेयसी अत्यायासकरानि कर्मपटलान् आचर्य बोधे भक्तिपथेथवाप्युचितताम् आयान्ति किं तावता क्लिष्ट्वा तर्कपथे परं तव वपुः ब्रह्माख्यमन्ये पुनः चित्तार्थत्वमृते विचिन्त्य बहुभिः सिद्ध्यन्ति जन्मान्तरैः कृष्ण त्वद्भक्तिस्तु कथारसामृतझरी निर्मज्जनेन स्वयं सिध्यन्ति विमलप्रबोधपदवीम् अक्लेश अक्लेशतस्तन्वती सिद्ध्यसिद्धिकरी जयत्ययि विभो सैवास्तु मे त्वत्पद